श्रीगणेशाय नमः। अथ श्री ब्रह्मचारिणी स्तोत्रम्। दधानाकरपद्माभ्यामक्षमालाकमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं। स्तोत्रम्। तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं। नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं। कवचं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहे च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी। अथ चन्द्रघण्टा स्तोत्रम्। पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं कञ्चनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं। स्तोत्रम्। आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं। चन्द्रमुखी इष्टदात्री इन्द्रमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं। नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं। रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्य कदाचन। श्रीब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु। ब्रह्मचारिणी स्तोत्रम्। दधानाकरपद्माभ्यामक्षमालाकमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा। ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां
गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं स्तोत्रम् तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं कवचं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहे च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी अथ चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्चनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्रम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इन्द्रमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदं कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्यकदाचन श्रीब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु ब्रह्मचारिणी स्तोत्रम् दधानाकरपद्माभ्यामक्षमालाकमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं स्तोत्रम् तपश्चारिणी त्वं हि तापत्रयनिवारिणी
ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं कवचं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहे च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी अथ चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्चनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्रम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इन्द्रमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदां कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्य कदाचन श्रीब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु ब्रह्मचारिणी स्तोत्रम् दधानाकरपद्माभ्यामक्षमालाकमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं स्तोत्रम् तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं कवचं त्रिपुरा मे हृदयं पातु
ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहे च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी अथ चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्चनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्रम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इन्द्रमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टा कवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदां कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्य कदाचन श्रीब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु ब्रह्मचारिणी स्तोत्रम् दधानाकरपद्माभ्यामक्षमालाकमण्डलुं देवी प्रसीदतु मयि ब्रह्मचारिण्यनुत्तमा ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां जपमालाकमण्डलुधरां ब्रह्मचारिणीं शुभां गौरवर्णां स्वाधिष्ठानस्थितां द्वितीयदुर्गां त्रिनेत्रां धवलवर्णां ब्रह्मरूपां पुष्पालङ्कारभूषितां पद्मवदनां पल्लवाधरां कान्तकपोलां पीनपयोधरां कमनीयां लावण्यां स्मेरमुखीं निम्ननाभिं नितम्बनीं स्तोत्रम् तपश्चारिणी त्वं हि तापत्रयनिवारिणी ब्रह्मरूपधरां ब्रह्मचारिणीं प्रणमाम्यहं नवचक्रभेदिनी त्वं हि नव ऐश्वर्यप्रदायिनी धनदां सुखदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं शङ्करप्रिया त्वं हि भुक्तिमुक्तिप्रदायिनी शान्तिदां मानदां त्वं हि ब्रह्मचारिणीं प्रणमाम्यहं कवचं त्रिपुरा मे हृदयं पातु ललाटं पातु शङ्करभामिनी अपर्णा सदा पातु नेत्रौ अधरौ च कपोलौ पञ्चदशी कण्ठं पातु मध्यदेशं पातु माहेश्वरी षोडशी सदा पातु नभो गृहे च पादयो अङ्गप्रत्यङ्गं सततं पातु ब्रह्मचारिणी अथ चन्द्रघण्टा स्तोत्रम् पिण्डजप्रवरारूढा
चन्द्रकोपास्त्रकैर्युता प्रसादं तनुतां मह्यं चन्द्रघण्टेति विश्रुता ध्यानं वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां सिंहारूढां दशभुजां चन्द्रघण्टां यशस्विनीं काञ्चनाभां मणिपुरस्थितां तृतीयदुर्गां त्रिनेत्रां खड्गदात्रिशूलचापधरां पद्मकमण्डलुमालावराभयकरां पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवन्दनां बिम्बाधारां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां क्षीणकटिं नितम्बनीं स्तोत्रम् आपदुद्धारिणी त्वं हि आद्याशक्तिः शुभापरा अणिमादिसिद्धिदात्री चन्द्रघण्टे प्रणमाम्यहं चन्द्रमुखी इष्टदात्री इन्द्रमन्त्रस्वरूपिणी धनदात्र्यानन्ददात्री चन्द्रघण्टे प्रणमाम्यहं नानारूपधारिणी इच्छामयी ऐश्वर्यदायिनी सौभाग्यारोग्यदायिनी चन्द्रघण्टे प्रणमाम्यहं रहस्यं शृणु वक्ष्यामि शैवेशि कमलानने श्रीचन्द्रघण्टाकवचं सर्वसिद्धिप्रदायकं विनान्यासं विना विनियोगं विना शापोद्धारं विना होमं स्नानं शौचादिकं नास्ति श्रद्धामात्रेण सिद्धिदां कुशिष्याय कुटिलाय वञ्चकाय निन्दकाय च न दातव्यं न दातव्यं न दातव्य कदाचन। श्रीब्रह्मचारिणी चन्द्रघण्टा देव्यार्पणमस्तु।